तथेति च प्रतिज्ञाय नोवाचाल्पं वचस्तथा तेन दर्शितमार्गोऽसौ नगरं प्रति जग्मिवान् विश्वामित्रोऽपि राजानं वञ्चयित्वा श्रमं ययौ कृतोद्वाह विधिस्तावद् विश्वामित्रो ब्रवीन्नृपम् वेदीमध्ये नृपाद्यत्वं देहि दानं यथेप्सितं राजोवाच किं ते भीष्टं द्विजब्रूहि ददामि वाञ्छितं किल अदेयमपि संसारे यशकामोऽस्मि साम्प्रतम् व्यर्थं हि जीवितं तस्य विभवं प्राप्य येन वै नोपार्जितं यशःशुद्धं परलोकसुखप्रदं विश्वामित्र उवाच राज्यं देहि महाराज वराय सपरिच्छदं गजाश्वरतरत्नाढ्यं वेदे मध्येति पावने व्यासोवाच मोहितो मायया तस्य श्रुत्वा वाक्यं मुनेन्द्रपः दत्तमित्युक्तवान् राज्यम् अविचार्य यदृच्छय गृहीतमिति तं प्राह विश्वामित्रोति निष्ठुरः दक्षिणां देहि राजेन्द्र दानयोग्यां महामते दक्षिणारहितं दानं निष्फलं मनोरब्रवीत् तस्माद्दानफलायत्वं यथोक्तां देहि दक्षिणां यत्युक्तस्तु तदा राजा तमोवाचातिविस्मितः ब्रूहि कियद्धनं तुभ्यं देयं स्वामिन्मयधुना दक्षिणानिष्क्रयं साधो वद तावत्प्रमाणकं दानपूर्त्यै प्रदास्यामि स्वस्थो भव तपोधन विश्वामित्रस्तु तच्छ्रुत्वा तमाह मेदिनीपतिं हेमभारद्वयं सार्धं दक्षिणां देहि साम्प्रतं दास्यामीति प्रतिश्रुत्य तस्मै राजातिविस्मितः तदैव सैनिकास्तस्य वीक्षमानाः समागताः दृष्ट्वा महीपतिं व्यग्रं तुष्टुवुस्ते मुदान्विताः व्यासोवाच श्रुत्वा तेषां वचो राजा नोक्त्वा किञ्चिच्छुभाशुभम् चिन्तयन् स्वकृतं कर्म ययावन्तःपुरे ततः किं मया स्वीकृतं दानं सर्वस्वं यत्समर्पितं वञ्चितोऽहं द्विजेनात्र वने पाटच्चरैरिव राज्यं सोपस्करं तस्मै मया सर्वं प्रतिश्रुतम् भारद्वयं सुवर्णस्य सार्धं च दक्षिणा पुनः किं करोमि मतिभ्रष्टा न ज्ञातं कपटं मुनेः प्रातरितोऽहं सहसा प्रतारितोऽहं सहसा ब्राह्मणेन तपस्विना न जाने दैवकार्यं वै हादैव किं भविष्यति इति चिन्ता परो राजा गृहं प्राप्तोति विह्वलः पतिं चिन्ता परं दृष्ट्वा राज्ञी पप्रच्छ
च कारणं किं प्रभो विमनाभासि का चिन्ता ब्रूहि साम्प्रतं वनात्पुत्रः समायातो राजसो यः कृतपुरा कस्माच्चोच्चसि राजेन्द्र शोकस्य कारणं वद नारातिर्विद्यते क्वापि बलवान् दुर्बलोऽपि वा वरुणोऽपि सुसन्तुष्टः कृतकृत्योऽसि भूतले चिन्तया दीक्ष्यते देहो नास्ति चिन्ता समामृतिः त्यज्यतां नृपशार्दूलस्वस्थो भव विचक्षणः तन्निशम्य प्रियावाक्यं प्रीतिपूर्वं नराधिपः प्रोवाच किञ्चिच्चिन्तायाः कारणं च शुभाशुभं भोजनं न चकारासौ चिन्ताविष्टस्तथा नृपः सुप्त्वापि शयने शुभ्रे लेभे निद्रां न भूमिपः प्रातरुत्थाय चिन्तार्तो यावत् सन्ध्यादिका क्रियाः करोति नृपस्तिस्तावद्विश्वामित्रः समागतः क्षत्रानिवेदितो राज्ञे मुनिः सर्वस्वहारकः आगत्योवाच राजानं प्रणामन्तं पुनः पुनः विश्वामित्रोवाच राजंस्त्यज स्वराज्यं मे देहि वाचा प्रतिश्रुतं सुवर्णं स्पृश राजेन्द्र सत्यवाग्भव साम्प्रतं हरिश्चन्द्रवाच स्वामिन् राज्यं तवेदं मे मया दत्तं किलाधुना त्यक्त्वान्यत्र गमिष्यामि मा चिन्तां कुरु कौशिक सर्वस्वं मम ते ब्रह्मन् गृहीतं विधिवद्विभो सुवर्णदक्षिणां दातुम् अशक्तोऽस्म्यधुना द्विज दानं ददामि ते तावद्यावन्मे स्याद्धनागमः पुनश्चेत्कालयोगेन तदा दास्यामि दक्षिणाम् इत्युक्त्वा नृपतिप्राह पुत्रं भार्यां च माधवीम् राज्यमस्मै प्रदत्तं भये मया वेद्यां सुविस्तरं हस्त्यश्वरथसंयुक्तं रत्नहेमसमन्वितं त्यक्त्वा त्रीणि शरीराणि सर्वं चास्मै समर्पितम्।